ॐ श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवविंशः पाठः गतपाठः प्रवृत्तः अथवा 29 पाठः। अस्मिन् पाठे तत्र सर्वादौ अस्माभिः माङ्गिनुङ् इति सूत्रस्य व्याख्यायां यः विमर्शः व्याख्यात्रा कृतः तत्र अस्माभिः चिन्तनं विहितं। नाम माङ् इति ङित् अपि भवति अङिदपि भवति, तत्रापि मतभेदः वर्तते। मास्तु इत्यादीनां रूपाणां सिद्ध्यर्थं तत्र सर्वलकारापवादत्वम् इति यदुक्तं तद् एतदर्थं न भवति, यतोहि तत्र माङ् इति ङिदभिन्नः मा इति वर्तते, परन्तु अपरे तु तथा न। प्रकृते मा इति ङिदेव वर्तते। अस्तु इति विभक्तिप्रतिरूपकम् अव्ययं स्वीकर्तव्यं भवति। तस्मात् प्रकृते प्रयोगस्य निर्वाहः भवति। अस्तु इति विभक्तिप्रतिरूपकम् अव्ययं चेत् तर्हि तत्र तु नाम तस्य लकारत्वं नास्ति इति कृत्वा तत्प्रबाध्य लुङ् न प्रवर्तते इति। तदनन्तरं स्मोत्तरे लङ् च इति सूत्रं पठितं। स्मोत्तरे माङि लङ् स्यात् लुङ् च इति तस्य सूत्रस्य उदाहरणं पठितं। क्षन्तव्यः अर्थः दृष्टः। तदनन्तरं तत्र चिलिलुङि इति लुङि विकरणप्रत्ययविधायकं सूत्रं पठितं। नाम लुङि परतः धातोः चिलि इति प्रत्ययः भवति, शपः अयम् अपवादः भवति इति पठितं। ततश्च चिलेः सिच् इति अग्रे सूत्रं पठितं। नाम चिलि इत्यस्य स्थाने सिच् इति आदेशः भवति। अत्र इतौ भवतः चित्करणस्य प्रयोजनं चित्स्वरः भवति, इत्करणस्य प्रयोजनम् अमंस्त इत्यादिषु अनिदितां हलोपधायाः इति इत्यादीनि यानि सूत्राणि तेषां प्रवृत्तिः न भवेत्, नाम न लोपः न प्रवर्तेत, तदर्थम् इदित्करणं कृतं वर्तते इति च पठितं। ततः तत्र अयं सिच् प्रकृते नापेक्षितः, अतः तस्य लोपविधारयकं सूत्रं पठितं। गातिस्था गुफा भूभ्यः सिचः परस्मैपदेषु इति। तस्य अर्थः दृष्टः यत् गातिस्था गुफा भूभ्यः सिचः लुक् भवति। अपि च गा इत्यनेन अत्र इणादेशः, नाम इणगतौ इत्यस्य स्थाने यः गा इति आदेशः इणोगालुङ् इत्यनेन विधीयते सः गृह्यते। पा इत्यनेन पानार्थकधातुः यस्य स्थाने पिबादेशः भवति वाग्धात्मः इत्यनेन सः पादधातुः अत्र गृह्यते इति इदं भाष्ये एव उक्तं भवति इति व्याख्यात्रा ध्वनितं। तदनन्तरम् अभूत् इति साधितं। ततश्च तत्र गुणस्य प्राप्तिः प्रदर्शिता। गुणस्तु अत्र न भवति, परन्तु न भूसुधियोः इत्यनेन सूत्रेण तत्र अस्माकं तन्नाम तत्र निषेधः भवति। तदपि सूत्रं पठितं।
तस्य अर्थः दृष्टः। भूसु एतयोः सार्वधातुके तिङि परे गुणः न स्यात् इति अर्थः दृष्टः। अतः अभूत् इति रूपं तत्र साधितं, नाम गुणरहितं रूपम् एतावता लब्धं वर्तते। यद्यपि तत्रापि अग्रे काचित् समस्या अथवा काचित् आपत्तिः, अनिष्टापत्तिः कथयिष्यते, तस्याः निवारणम् अग्रे करिष्यते। तद् वयम् अनुपदमेव पठिष्यामः। भूसुवोस्तिङि इति सूत्रं यावत् अस्माभिः तत्र पठितं। गतपाठस्य अन्ते व्याख्यायाश्च पङ्क्तयः इत्थं पठिताः। भूसुवोस्तिङिदेर्गुणः इत्यतः गुण इति नाभ्यस्तस्याचिपति सार्वधातुके इत्यतः नेति सार्वधातुके इति च अनुवर्तते। एतयोरिति भूसु इत्यनयोः इत्यर्थः। इह षूं प्राणिगर्भविमोचने इति लुग्विकरणस्य एव ग्रहणं, न तु सुवतिसूयत्योः शविकरणशन्विकरणयोरपि तत्र तिङो विकरणेन व्यवधानात् इति एतावान् विषयः गतपाठे व्याख्यायामपि स्पृष्टः। इत्यासीत् 39तमः पाठः अस्माकं क्रमे प्रकरणस्यास्य। एवं खलु? इदानीं तावत् अस्य प्रकरणस्य अस्माकं क्रमे, नाम भुवादिप्रकरणस्य अस्माकं क्रमे 30 पाठः तत्र अग्रे भवत्यारब्धः। सम्यक्। सचायन् 30 पाठः भवत्येवं। तत्र कथयति अग्रे। अथ अभूत् इत्यत्र तकारस्य इडागमम् आशङ्कितुमाह। यथा उस्य पदान्तात् इत्यत्र आशङ्काव्याजेनैव सूत्रं बोधितवान्, तद्वत् प्रकृतेपि आशङ्काव्याजेन एव अग्रे अस्ति स्वप्रकृते इति सूत्रं पठ्यमानं वर्तते, पठिष्यमाणं वर्तते, तदपि बोधयिष्यति। एवं खलु? तदेव, नाम इडागमः स्यात् इति आशङ्कितुमाह। ईडागमः न ईडागमः। ईडागमः। अस्तु अस्तु, मया एव दोषः आचरितः। तकारस्य ईडागमः स्यात्। अत्र ह्रस्वः ईकारः नास्ति, दीर्घः ईकारः वर्तते। नाम तद् नाम तकारस्य ईडागमः इति कथयामः चेदपि गुणः भवितुमर्हति। तकारस्य इडागमः इति कथयामः चेदपि गुणः भवति। अतः व्याख्यातुः सन्धियुक्तं पदं दृष्ट्वा अहं भ्रान्तः, भ्रान्त्या च इडागमः इत्युक्तवान्। ईडागमः इति यद्यपि व्याख्यातुर्नायं दोषः, मदज्ञानम् अथवा मत्प्रमादः अत्र कारणं भवति। अस्तु अस्तु, तर्हि कथम् अत्र तकारस्य ई इति आगमः भवति? ईडागमः यदि स्यात् तर्हि किं स्यात्? अभू ईत् गुणः, भू इत्यस्य गुणः भविष्यति, अथवा यण् भविष्यति। गुणः नास्ति चेत् यण् भविष्यति। गुणः तु निषेधः उक्तः। यण् चेत् अभू व ईत्, अभ्वीत् इति किमपि अनिष्टं रूपं लप्स्यते। परन्तु इडागमः कथमाशङ्क्यते, कथं तस्य प्राप्तिः अत्र उपस्थाप्यते इति चेत् तदर्थम् अग्रे अत्र सूत्रम् एव अस्माभिः पठनीयं वर्तते। सम्यक्। तत्र कथयति, किं कथयति इति चेत् सूत्रं
अस्ति सिचो पृक्ते इत्यस्ति। इदं हि सूत्रम् अत्र अस्माभिः वर्तते पठनीयम्। तत्र सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। नाम सामान्यतया यद्यपि पदच्छेदविषये एव अत्र महती चर्चा अस्ति अग्रे। अस्तिश्च सिच्च, अस्ति सिच् समाहारद्वन्द्वः, तस्मात् अस्ति सिचः। कौमुद्यां तु अत्र सूत्रार्थः वक्ष्यते सिच् च अस्च, सिचस् समाहारद्वन्द्वः। अस्ति चासौ सिचश्च, अस्ति सिचस्, तस्मात् अस्ति सिचः, अस्ति सिचः। परन्तु अस्ति सिचस् इति अस्ति तर्हि पञ्चम्यन्तं तु अस्ति सिचसः इति स्यात्। सिच् च कथं अग्रे अत्र मूले एव वक्ष्यते। सिच् च अस्च इति समाहारद्वन्द्वः सिचस्, अस्ति चासौ सिचस्, सिचश्च अस्ति सिचस्। एवं खलु, अस्ति सिचसः इति किमपि अग्रे वक्ष्यते, भविष्यति, अस्मिन् विषये स्पष्टता भविष्यति। भवतु, आहत्य द्वे पदे स्तः। अस्ति सिचः इति एकं पदं स्थापयामः, अपृक्ते इति च अपरं पदं सद्यः भवतु। अस्ति सिचः इति पञ्चम्यन्तम्, अपृक्ते इति तत्र सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। निमित्तसप्तमी अर्थात् तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषायाः अत्र प्रवृत्तिः भवति इति अवधेयम्। सम्यक्। एतेन सूत्रेण च 30तमस्य पाठस्यापि अस्माकं क्रमे बुहादिप्रकरणस्य आरम्भः भवति। नाम बुहादिप्रकरणस्य 30तमस्य पाठस्य आरम्भः जातः भवति। अस्तु, प्रकृतमनुसरामः। तदेव व्याख्यातारम् एव अनुसरामः। कथयन्नस्ति अस्तिश्च सिच् इति समाहारद्वन्द्वात् सप्तमी। नाम आद्यस्तरे सामान्यतया सरलतया विग्रहः उच्यमानः वर्तते। यद्यपि अयं विग्रहः अत्र नाङ्गीकरिष्यते, पश्चात् प्रकारान्तरेण अत्र विग्रहः वक्ष्यते। कथयति ब्रुव ईट् इत्यतः ईट् इत्यनुवर्तते। सप्तमाध्यायस्य तृतीयपादस्य 96तमं सूत्रमिदं भवति। वयं पश्यन्तः स्मः। आङ्गम् इदं सूत्रं, नाम अङ्गस्य इति अधिकारे इदं सूत्रं भवति। सम्यक्। तत्र कथयति अग्रे तस्मादित्युत्तरस्य इति परिभाषया अस्ति सिचः इति पञ्चमी, अपृक्तस्य इति षष्ठीं प्रकल्पयति। अपृक्तस्य इति न, अपृक्ते, सत्यं सम्यगेव उक्तम्। अस्माभिः अत्र किञ्चित् इतोपि योजनीयं पङ्क्तेः समन्वयनाय। पुनः वदामि, एतां पङ्क्तिं पुनः पश्यन्तु। तस्मादित्युत्तरस्य इति परिभाषया अस्ति सिचः इति पञ्चमी, सम्यक्, अपृक्तस्य इति षष्ठीं प्रकल्पयति। नाम अपृक्ते इति सप्तम्यन्तं यत् पदं श्रूयमाणम् अस्ति सूत्रे, तत् षष्ठ्यन्ततया लभ्यते इति भावः। कुतः? स्मरेयुः भवन्तः, पूर्वं डस्सीधुट् इत्यत्र इत्यादौ काचित् परिभाषा पठिता। का? उभयनिर्देशे पञ्चमी निर्देशो बलीयान् परत्वात्, तस्मिन्निति निर्दिष्टे पूर्वस्य इति पूर्वं भवति, तस्मादित्युत्तरस्य इति परतः भवति। अतः प्रकृते नाम सप्तम्यन्ततया श्रूयते यत्पदं किम् अपृक्ते, तत् षष्ठ्यन्ततया विपरिणम्य अस्माकं सविधे लब्धं भवति अपृक्तस्य इति। तर्हि अपृक्ते परे इति अर्थः न लभ्यते। सः अर्थः दुष्टः, यः मया पूर्वमुक्तः। अर्थः कः? अपृक्तस्य इति। एवं खलु? अस्ति सिचः परतः
यः अपृक्त् वर्तते तस्य ईडागमः भवति इति अर्थः अत्र ज्ञातः भवति। तदेव कथयति अग्रे व्याख्याता। ततश्च अस्तेः सिचश्च परस्य, साक्षात् तथैव यथा डः सीधुट् इत्यत्र डात् परस्य सस्य धुडागमः स्यात्। तद्वद् प्रकृतेपि अस्ति सिचः नाम अस्तेः सिचश्च परस्य अपृक्तस्य सप्तमी षष्ठ्यन्ततया परिवर्तिता। अपृक्तस्य ईडागमः स्यात् नाम ईडागमो भवति इति प्राचीनाः व्याचक्षते इति अस्माकं सूत्रार्थकरणशैली नास्ति। प्राचीनैः वैयाकरणैः इत्थम् अत्र व्याख्यानं क्रियते। व्याचक्षते नाम व्याख्यानं क्रियते इति भावः। एवं खलु। एवं तर्हि प्रकृते तत्र कथयति तथा सति नाम एवं रीत्या यदि सूत्रार्थः क्रियते तर्हि कथयति लुङि अस्तेर्भूभावे नाम लुङि परतः अस् धातुः यः वर्तते तस्य भू इति आदेशः भवति केन अस्तेर्भूः इति अग्रे पठिष्यते। अभूत् इति न स्यात् नाम अभूत् इति रूपं न स्यात्। एवं खलु। वनवः कथयति भूभावस्य स्थानिवत्वेन यतोहि अस् धातोः अपि लुङि किं रूपम् अभूत् इत्येव तत्र मूलतः अस् धातुः भवति तस्य स्थाने लुङि परतः तत्र भू इति आदेशः उच्यते। कथयति नाम अभूत् इति कुतः न स्यात् कथयति नाम कथं सति नाम तथा सति इत्युक्तवान् खलु। कथं सति यथा प्राचीनैः सूत्रार्थः कृतः वर्तते कस्य अस्ति स्योपृक्ते कौमुद्याः सूत्रार्थं प्रति तु वयम् इतोपि नागताः स्मः। तैः कथं सूत्रार्थः कृतः नाम अस्तेः सिचश्च परस्य अपृक्तस्य ईडागमः स्यात् इति कथ्यते तैः। तर्हि तदेव अस् धातोः लुङ् क्रियते तस्य स्थाने भू इति आदेशः क्रियते। अभूत् इति साधयामः यथा पूर्वं सर्वं विकरणप्रत्ययः कृतः तस्य लोपादिकं सर्वं कृतं। कथयति कुतः भूभावस्य स्थानिवत्वेन अस्तितया नाम अत्र यः भू इति आदेशः क्रियते तस्य स्थाने नाम स्थानिवद्भावेन तस्य अस्तित्वं वर्तते नाम अस्ति इति धातोः धर्मः तस्मिन् वर्तते। तत्र पृक्तस्य हलः ईडागमस्य दुर्वारत्वात्। एवं खलु स्थानिवद्भावेन अस् इत्यनेन भू इति भावः लब्धः अस् धर्मः भू इत्येतस्मिन् प्रविष्टः अपि च ततः परतः अपृक्तः हल् वर्तते ति इत्यस्य त् यस्य इकारस्य लोपः कृतः वर्तते अतः ईडागमः स्यादेव। दुर्वारत्वात् तस्य वारणं कर्तुं दुश्शकं स्यात् वारयितुं न शक्येत इति। कथयति तथा अगात् अस्थात् अपात् अगात् इत्यत्र तदेव इणधातुः भवति अस्थात् इत्यत्र स्था धातुः भवति अपात् इत्यत्र पा धातुः भवति इत्यादावपि गातिस्था इति सिचः लुक्यपि गातिस्था उभावुभ्यः सिचः परस्मैपदेषु अत्र अगा सिचत अस्था सिचत अपा सिचत इति स्थितिः भवति। गातिस्था उभावुभ्यः सिचः परस्मैपदेषु इत्यनेन सिचः लुक् क्रियते। नाम लुकि अपि कथयति स्थानिवत्वेन सिचः परत्वात् ईडागमः स्यात्। एवं खलु नाम सिचः कः विहितः कः आदेशः विहितः लुक् इति आदेशः विहितः। सः आदेशः स्थानिवद्भावेन
सिज् धर्मं प्राप्नुयात्। सिज् धर्मं यदि प्राप्नुयात् तर्हि ततः परस्य अपृक्तस्य नाम अगात् इत्यत्र त अन्ते अन्त्यस्य, अस्थात् इत्यत्रापि अन्त्यस्य त इत्यस्य, अपात् इत्यत्रापि अन्त्यस्य त इत्यस्य ईडागमः स्यात्। एवं खलु। अतः तत्र ईडागमे सति अनिष्टानि रूपाणि भवेयुः निश्चयेन। अगा ईत् अगेत् गुणानन्तरम् अस्थेत् अपेत् इत्यादीनि अनिष्टानि रूपाणि स्युः वा न वा। तर्हि काशिकायाम् अथवा काशिकायां वा अथवा प्राचीनैः यः सूत्रार्थः उक्तः कः, अस्तेः सिचश्च परस्य अपृक्तस्य ईडागमः स्यात् इति, सः दोषग्रसितः वर्तते। अर्थात् अनपेक्षितस्थलेषु तस्य प्राप्तिः जायमाना वर्तते, अनिष्टप्राप्तिः च जायमाना वर्तते। सम्यक्। तर्हि किं? तर्हि उपायः अन्वेष्टव्यः। शतकोटिदरिद्राणाम् अनन्तकोटि उपायः। किञ्च वस्तुतः नव्यः प्राचीनस्य शत्रुः नास्ति, नाम तस्य सिद्धान्तान् खण्डयति। अतः परिष्कारः एषः। मानवबुद्धिः अस्ति, अभावः अथवा न्यूनता क्व वा न जायते, सर्वत्र जायते। दीक्षितः किं दोषान् न कृतवान् अस्ति वा? नागेशेन ते दोषाः सम्यक् कृताः। नागेशस्यैव सिद्धान्तेषु अर्वाचीनां ततः उत्तरवर्तिनामपि बहूनां विप्रतिपत्तिः वर्तते। एवं खलु। एतत् प्रचलति एव, परन्तु योग्यं किम् अस्ति, लक्ष्यं किम् अस्ति, तदस्माभिः द्रष्टव्यं भवति। सा विवेकबुद्धिः अस्माकीनां भवति, यदस्माभिः किं ग्राह्यं किं त्याज्यम् इति अस्तु। यत्र तर्कः वर्तते, प्राबल्यं वर्तते, तत्तु निश्चयेन ग्राह्यमेव भवति। नान्य उपायः अस्तु। कथयति अतः प्रकारान्तरेण व्याचष्टे। अतः इदानीं प्रकारान्तरेण अत्र व्याख्यानं करोति इति भावः। कथयति सिच्च अस्च इत्यादिना मूले प्रकारान्तरेण विग्रहं प्रदर्शयन् अस्ति। सिच च अस्च इति समाहारद्वन्द्वः। एवं खलु। सिचस्, सिच च अस्च सिचस्, एवं खलु। कथयति अग्रे, नाम अस्मिन् समाहारद्वन्द्वे एव काचित् विप्रतिपत्तिः प्रकट्यते, ततः तस्य परिष्कारः क्रियते। कथयति ननु सिचस् शब्दे सिच शब्दस्य, नाम सिचस् शब्दः इत्यत्र समाहारद्वन्द्वः इत्युक्तवान् खलु। तत्र पूर्वपदं किं सिच् इति अस्ति, उत्तरपदं किम् अस् इति अस्ति। कथयति सिच शब्दस्य पूर्वखण्डस्य अन्तर्वर्तिविभक्त्या, नाम सुबोधातुप्रातिपदिकयोः इत्यनेन यः लुग् जातः वर्तते, सा च समासप्रक्रिया पठिता अस्ति, भवन्तः जानन्ति। तां विभक्तिम् आश्रित्य कथयति पदत्वात्, पदत्वम् अस्ति कस्य, सिच् इत्यस्य, प्रत्ययलोपे प्रत्ययलक्षणम् इति भावः। कथयति चोः कुः इति कुत्वप्रसङ्गः इत्यतः आह। चोः कुः इत्यनेन कुत्वम् अत्र प्राप्तं भवति, एवं खलु। अतः कथयति किमाह इति चेत् सिच् शब्दस्य सौत्रं भत्वम्। एतहि कुत्वं यदि जातं तर्हि किं स्यात्, सिक् अस् पुनः जष्ट्वमपि स्यात्, सिगस् इति स्यात्, परन्तु सूत्रे तु तथा न प्रयुक्तं। सिचः इत्येव तत्र प्रयुक्तं। सिचस् इत्यस्य एव तत्र काचित् सकारस्य तत्र विसर्गद्वारा सिचः इति श्रूयते, नाम सिचस् इति शब्दः एव प्रयुक्तः तत्र। चकारः तथैव श्रूयते, तस्य कुत्वं वा जष्टुं वा न दृश्यते इति भावः। कथयति सिच् शब्दस्य सौत्रं भत्वं, नाम सिच् शब्दः यः वर्तते तस्य सौत्रत्वात् भत्वम् अत्र अङ्गीकर्तव्यम्, एवं खलु।
तेन किं भत्वं सम्पाद्य सञ्चयन् तेन किं कथयति। तथा च भत्वेन पदत्वस्य बाधात् न कुत्वमिति भावः। नाम प्रकृते भत्वद्वारा पदत्वस्य बाधः क्रियते। तस्मात् कुत्वम् अत्र न भवति, नाम कुत्वस्य प्रवृत्तिरत्र न भवति इति भावः इति उच्यते। यतोहि भसंज्ञा पदसंज्ञायाः बाधिका भवति इति वयं जानीमः। पदत्वमेव नास्ति, यत् चोः कुः इत्यस्य कृते अपेक्षितं तर्हि कुत्वमपि कुतः, एवं खलु। अतः सिच् च अस्च सिचस् इति समाहारद्वन्द्वः सिद्धः भवति। कथयति अग्रे, ननु सिचस् शब्दे, नाम सिचस् इति सकारान्तः यः वर्तते, अस् इत्यनेन एव अस्तेः लाभात्, एवं खलु। नाम सिचस् शब्दे अस् इति यः स्वीक्रियमाणः वर्तते तेनैव असधातोः अत्र प्राप्तिः भवति खलु। कथयति, नाम एवं रीत्या यदि विग्रहः क्रियते, यथा भवता आरब्धं वर्तते, भवता तत्र श्रीमता भट्टोजीदीक्षितेन यथा विग्रहः आरब्धः वर्तते, कथयति लाभात् अस्तिग्रहणं किमर्थम् इत्यतः, नाम अस्तिग्रहणमत्र कुतः कर्तव्यं, व्यर्थं खलु इत्यतः आह, नाम अतः कथयति। किं कथयति तदग्रे पश्यामः। अस्ति इति अव्ययेन कर्मधारयः इति। नाम अत्र अस्ति इति यदस्ति तद् अव्ययं वर्तते, सः असधातुः इति नास्ति। असधातुः तु अत्र गृहीतः, क्व सिच् च अस्च। अस्ति इति कः अस्ति, अस्ति इति अव्ययं वर्तते, विभक्तिप्रतिरूपकम् अव्ययं, तदेव कथयन्नस्ति अग्रे। अस्ति इति नाम व्याख्याता कथयन्नस्ति, अस्ति इति विभक्तिप्रतिरूपकम् अव्ययं, मूले अपि उक्तं खलु, अस्ति इति अव्ययेन कर्मधारयः, नाम अस्ति इति पूर्वपदं भवति अव्ययरूपं, सिचस् इति समाहारद्वन्द्वस्थम् उत्तरपदं भवति। अतः अस्ति सिचस् इत्यनयोः प्रकृते प्रकृते कर्मधारयः विधीयते इति भावः। नाम अस्ति इति सिच् अपि च अस् इत्यनयोः द्वयोः विशेषणं भवति, अतः विशेषणसमासः, तत्रापि कर्मधारयसमासः एषः भवति इति भावः। एवं खलु तत्पुरुषसमानाधिकरणः कर्मधारयः पूर्वं विस्तरेण पठितः वर्तते। अस्तु, कथयति अस्ति इति व्याख्यातः उक्तं खलु, अस्ति इति विभक्तिप्रतिरूपकमपि लुप्तसुब्विभक्तिकं, नाम यस्मात् अव्ययादाप्सुकः इत्यनेन लोपः भवति, अव्ययं तत् विद्यमानार्थकं। कः अर्थः तस्य, विद्यमानः अथवा विद्यमानं, विद्यमाना वा किमपि, अव्ययस्य तु यः कोऽपि अर्थः भवितुमर्हति, नाम यत्किमपि लिङ्गं भवितुमर्हति, अलिङ्गमेव तद् वस्तुतः। एवं खलु कथयति, तेन सिचस् शब्दस्य कर्मधारयः इत्यर्थः। नाम तत्र सिचस् शब्दः यः वर्तते तेन सह कर्मधारयः वर्तते इति। अस्ति इति पूर्वपदं, सिचस् इति अपरं पदं, तदेव कथयति। तथा च अस्ति सिचस् इत्येकं पदं स्थितम् इत्यर्थः। सम्यक् कथयति अग्रे, ततः पञ्चम्या सौत्रो लुक् इति मूले पश्यन्तु। ततः नाम अस्ति सिचस् इति योऽयं शब्दः वर्तते इत्येतस्मात् पञ्चमी अत्र उत्पद्यते। नाम पञ्चम्याः विधानम् अत्र कुर्मः, तस्याः सौत्रो लुक् भवति, नाम सौत्रत्वात् लुक् भवति। केन स्मारयति, सुपां सुलु इत्यनेन इति शेषः। सुपां सुलु पूर्वसवर्णात् ध्येयाडाड्याजालः इत्यनेन सौत्रः लुक् भवति इति भावः। समीचीनं कथयति। तथा च अस्ति सिच इति पदात् लब्धार्थमाह, नाम अस्ति सिचः इति यत् पदं वर्तते, अस्ति सिचः इत्यत्र पञ्चमी वर्तते, परन्तु अर्थः भिन्नः वर्तते।
पञ्चम्याः च लुक् तत्र सौत्रत्वात् जातः वर्तते, अन्यथा अस्ति सिचस् इत्यत्र अस् इति प्रत्ययः पुनः योजनीयः, नाम ङसि इत्यस्य अस् इति इतोपि योजनीयः। अस्ति सिचसस्, अस्ति सिचसः इति वक्तव्यं पञ्चमी विभक्तेः एकवचने, परन्तु पञ्चम्याः लुक् जातः वर्तते। सम्यक्। तर्हि एवं रीत्या विग्रहानन्तरम् अत्र कः अर्थः लभ्यते तदेव कथयति अग्रे, नाम व्याख्याता इङ्गितं करोति। विद्यमानात् सिचः अस्तेश्च परस्य इति मूले पश्यन्तु। विद्यमानात् सिचः अस्तेश्च परस्य, नाम तत्र अस्ति अस् इति धातोः परतः, नाम सिच् इत्यस्मात् परतः तत्र अपृक्तस्य ईडागमः तदा भविष्यति यदि सः तत्र स्वयं विद्यमानः वर्तते, साक्षात् विराजते। एवमेव सिचः परतः अपृक्तस्य ईडागमः तदा भविष्यति यदा सः सिच् तत्र स्वयं विद्यमानः वर्तते, साक्षात् विराजते, विद्यमानत्वं तस्य स्यात्। अयमर्थः लभ्यते। पश्यन्तु, विद्यमानात् सिचः अस्तेश्च परस्य अपृक्तहलः ईडागमः स्यात्। अपृक्तहलः इति अर्थः कुतः लब्धः तदग्रे व्याख्याता कथयन्नस्ति। कथयति, उतो वृद्धिर्लुकि हलि इत्यतः अनुवृत्तस्य हलि इत्यस्य षष्ठ्या विपरिणाम इति भावः। नाम षष्ठ्यन्ततया अत्र विपरिणमय्य हलि इति अत्र लभ्यते, अत्र आयाति इति भावः हलः इति। एवं खलु। ततः एवम् अर्थः लब्धः। अग्रे कथयति, इतीटनेहेति। पश्यन्तु, इति ईट् न इह। इह नाम क्व, यत्र विचारः आरब्धः वर्तते। अनेन सूत्रेण अभूत् इत्यत्र ईडागमः न इत्यर्थः। एवं खलु। कुतः तदेव व्याख्यात्रा जिज्ञासा उत्पाद्यमानः वर्तते। कुत इत्यतः, कुतः कथयति, सिचोलुकालुप्तत्वात् नाम विद्यमानत्वविशेषणेन, विद्यमानत्वविशेषणं कदा जातं यदा अस्ति इति विद्यमानार्थे अव्ययं स्वीकृतं सिचस् इत्यस्मादेव सिच् अपि च अस् इत्यनयोः द्वयोः ग्रहणं कृतं। सम्यक् कथयति, विद्यमानत्वविशेषणेन लुप्तात् सिचस्य परस्य न इति भावः। एवं खलु। नाम सिच् तत्र विद्यमानः स्यात्, यत्र तु लुप्तः, गाथिसागुहाबुभसि च परस्मैपदेषु, तत्र तु अयम् ईडागमः न। कथयति, एवञ्च अगादित्यादावपि, अगात् अपात् अस्थात् इत्यादयः परिगणिताः खलु। लुप्तात् सिचः परस्य अस्तेर्लुङि कृतभूभावात् परस्य च न इति उक्तप्रायं, नाम एतेन सोऽपि विषयः उक्तः एव भवति। नाम तेभ्योऽपि तत्र परतः अपृक्तः यः वर्तते, तत्र अपृक्तः हल्, तस्य ईडागमः न भवति। परन्तु प्राचीनैः तु यः सूत्रार्थः कृतः, अस्तेः सिचश्च परस्य अपृक्तस्य ईडागमः स्यात् इति, तथा चेत् अभूत् इत्यत्रापि, अगात् इत्यत्रापि, अस्थात् इत्यत्रापि, अपात् इत्यत्रापि, सर्वत्रापि ईडागमः स्यात्, अनिष्टानि च रूपाणि स्युः। अतः युक्त्या प्रकृतस्य सूत्रस्य एव अर्थभेदेन, नाम प्रकृतसूत्रेण एव एवं सत्यं, प्रकृतस्य सूत्रस्य एव अर्थान्, नाम अपेक्षितम् अर्थं प्रकल्प्य अनिष्टापत्तिः या जायमाना आसीत् सा वारिता यत्नेन ग्रन्थकारेण इति भावः। सम्यक्। तर्हि अपेक्षा का?
ईडागमः शङ्कितः पुनः निवारणं कृतम् अपेक्षा का अपेक्षा तु आतीत् इत्यादिप्रयोगसाधनवेलायाम् अग्रे स्फुटीभविष्यति अतः सातत्यगमने इति धातौ ईत् तत्र ईडागमस्य श्रवणं तत्र भविष्यति। सम्यक् एवमेव भवन्तः चिन्तयेयुः च्लिः कृतः तस्य सिजागमः कृतः श्रवणं तु नास्ति एतावत्। अपेक्षा का इति चेत् अत्र अपेक्षा नास्ति। अकार्षीत् अहार्षीत् इत्यादिषु तस्य श्रवणं भविष्यति अग्रे। ऐधिष्ट इत्यत्र अपि श्रवणं भविष्यति अग्रे, परन्तु तत्र तत्र प्रयोगेषु सप्रयोजनकः अयं च्लि वा सिच् वा अथवा ईडागमो वा प्रकृतेऽपि प्राप्तः, परन्तु युक्त्या वारितः, निवारणं तस्य कृतम् इति भावः। सर्वोपि सैद्धान्तिकः विचारः एषः, परन्तु श्रोतव्यः, अग्रे लाभाय भविष्यति, यत्नेन च श्रोतव्यः, सर्वविधप्रयत्नेन श्रोतव्यः। तेन अग्रिमः विषयः नाम अग्रे यदा एतेषाम् उपस्थितिः भविष्यति, एतैः सह अन्येपि सिद्धान्ताः अग्रे योजयिष्यन्ते, तेषाम् अवगमने अस्माकं सारल्यं भविष्यति। अतः समीचीनं भवतु। ततः किमग्रे उच्यते तत् पश्यामः। ऐधीषीति अग्रे दलप्रयोजनमुच्यते। तत्र अस्ति स्योपृक्ते इत्यत्र नाम तदेव अविद्यमानात् सिचः परस्य अपृक्तस्य हलः ईडागमः स्यात् इति खलु उक्तं। तत् कुत उच्यते इति चेत् ऐधिषि इति मूले उक्तम्। अयं प्रयोगः यद्यपि अग्रे साधयिष्यते, परन्तु प्रकृते दलप्रयोजनदृष्ट्या किञ्चिदस्य विषये सामान्येन श्रोतव्यम्। कथयति एधधातोः लुङि एधलुङ् एधल्ल उङावितौ भवतः उत्तमपुरुषस्य एकवचनम् एवं खलु। इट् उत्तमपुरुषस्य एकवचने आत्मनेपदपक्षे कः प्रत्ययः भवति? त आताञ्झ थासाथान्धम् इट् वहिमहि इट् इति भवति। सम्यक्। अतः का स्थितिः जाता? एध इ धकारस्य अकारः इति संज्ञकः लुप्यते। एध इ कथयति अत्र इकारस्य सिचः परत्वेऽपि अत्र तदेव चिलिनुङ् इत्यनेन नाम लुङः विषयः। चिलिनुङ् इत्यनेन चिलिप्रत्ययः तस्य सिच् चिले सिच् इत्यनेन सिजादेशः अडागमः अड् न भवति आडागमः भवति। अजादयः धातवः ये सन्ति तेषाम् आडागमः भवति। तत् एधधातुपठनवेलायामेव स्पष्टीकरिष्यते। सम्यक्। कथयति इकारस्य सिचः परत्वेऽपि नाम इटः इ यः वर्तते सिचः परतः वर्तते, विद्यमानात् सिचः एव परतः वर्तते, तस्य लोपः न जातः वर्तते सिचः। कथयति हल्त्वाभावात् नाम इट् यः प्रत्ययः विहितः उत्तमपुरुषस्य एकवचने यस्य इ इति अवशिष्यते, तस्य हल्त्वं नास्ति नाम तद्व्यञ्जनं नास्ति, सः तु स्वरः वर्तते। कथयति हल्त्वाभावात् ईडागमः नेरिभावः इति नाम ईडागमः तत्र न भवति इति भावः। सम्यक्। अतः यतोहि अत्र ईडागमः यदि स्यात् तर्हि तु ऐधिष्ट इति रूपं न भवति स्म। तत्र ऐध् इ ई अर्थात् ईडागमो भवति स्म। ई ष्ट नैव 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 तथा ऐधि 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 इति तु ईडागमः अस्ति खलु नाम आर्धधातुकस्य डबलादेः। सिचः अनन्तरम् इकाराच्च पूर्वं नाम इकारः कः? यः अन्ते प्रत्ययभूतः वर्तते
न तु आगमरूपः। ऐधिषि इत्यत्र आगमोऽपि वर्तते। कः? धकारोत्तरवर्ती इकारः, सः सिचः विधीयते केन? आर्धधातुकस्य लवलादेः। तदग्रे स्फुटीभविष्यति विस्तरेण। सम्यक्। एवञ्च तदेव नाम तत्र ईडागमः यदि स्यात् तर्हि ऐध ष ई इ यदा सिचः परतः खलु ईडाभवम् ऐध ऐधीष ई इ ऐधीषी इति दीर्घः ईकारः अनिष्टः अन्ते श्रूयते स्म। तदेव कथेन अस्ति ऐधिष्टा कथयति एधधातोर्लुङि प्रथमपुरुषस्य एकवचनं नाम अत्र आडागमः भवति, अडागमो न भवति। आडागमे च सति आटश्च इत्यनेन वृद्धिः भवति इति। आटश्च इति यद्यपि अस्माभिः पूर्वं पठितं वर्तते, परन्तु अनुपदमेव अग्रे तस्य पुनः स्मरणं विशेषेण भविष्यति एधधातोः पठनवेलायाम् अथवा सर्वत्र तत्र यत्र अजादयः धातवः अग्रे पठिष्यन्ते। सम्यक् कथयति। अत्र नैव ऐधिष्ट इति तु भिन्नः विचारः आरब्धः भोः। सः तु अपृक्तविषये विचारः आरब्धः वर्तते। ऐधिषि इत्यत्र विचारः तु पूर्वमेव समाप्तः। क्व? पश्यन्तु, अत्र इकारस्य सिचः परत्वेपि हल्त्वाभावात् ईडागमो न भवति। सम्यक्। तत्र तु एतावदेव अस्ति, नाम परतः इ अस्ति, सः तु तत्र हल् न भवति, अपृक्तसंज्ञकः अस्ति अङ्गीकुर्मः, परन्तु अपृक्तसन् हलपि खलु अपेक्षितः, अतः सः हल् न भवति इति कारणेन तत्र एवं खलु ईडागमो न भवति इति भावः। समीचीनम्। ततः परम् अन्यस्य दलप्रयोजनस्य प्रश्नः कृतः अस्ति। अपृक्तस्य इति किं? मूले पश्यन्तु। ऐधिष्ट इति एवं खलु। तत्र कथेन अस्ति एधधातोर्लुङि प्रथमपुरुषैकवचनम्। अत्र एध त इति प्रत्ययः, त आताञ्झ चिलेः सिचः इडागमः आडागमः धातोः आ एध इ स ता कथयति। अत्र त इत्यस्य सिचः परत्वे अपि एकाल् प्रत्ययत्वाभावेन अपृक्तत्वाभावात् ईडागमो नेति भावः। एवं खलु। सिचः परतः हल् अस्ति, परन्तु सः हल् अपृक्तसंज्ञां न भजते। यतोहि अपृक्तः कः? अपृक्त एकाल् प्रत्ययः इत्युच्यते। त इति तु एकाल् प्रत्ययः नास्ति, सः तु अनेकाल् अस्ति, अल्द्वयं तत्र वर्तते। एवं किल। पूर्वं नाम ऐधिषि इत्यत्र उत्तमपुरुषस्य एकवचने तत्र तु इकारः यः वर्तते सः एकाल् अस्ति अङ्गीकुर्मः, परन्तु सः हल् नास्ति। अपेक्षितः हल् रूपः एव अपृक्तः, तत्रैव ईडागमः नान्यत्र। तच्च आतीत् इत्यादिषु अग्रे अचिरेण एव अथवा अनुपदमेव अग्रे स्फुटीभविष्यति। समीचीनं। ततः अग्रे कथयति। तर्हि प्रथमपुरुषस्य एकवचने रूपं सिद्धं। किम्? अभूत् इति। किञ्च अस्ति स्योपृक्ते इति सूत्रमपि सूक्ष्मतया पठितम् अभूत्, तस्य दलप्रयोजनमपि दृष्टं। तत्र हलः इति यदनुवृत्तम् अपृक्तस्य इति तु अपृक्ते इति सप्तम्यन्ततया षष्ठ्यन्तं यथा यथा लब्धम् उभय निर्देशे पञ्चमी निर्देशो बलीयान् इत्यादिकं सर्वं तत्सर्वमपि स्पष्टम्।
अपि च अत्र कृतश्रमः अग्रे फलवान् भविष्यति। अस्ति स्योपकृते इत्यनेन बहूनि कार्याणि साधनीयानि सन्ति अग्रे। भवतु अग्रे उच्यते प्रथमपुरुषस्य द्विवचनस्य क्रियापदमिदानीम् उच्यमानं वर्तते। किं तद् अभूताम् इत्यस्ति। कथयति तत्र लुङस्तसि नाम धातुः स एव तस् एवं खलु भूतस् कथयति तस्य तामादेशः केन तस्थस्थमिपान्तान्तन्तामः भूतां सम्यक् चिलिः इति विकरणप्रत्ययः तस्य केन चिलेः सिच् क्षन्तव्यः चिलिलुङि तस्य सिजादेशः चिलेः सिच् अडागमः अ भू स ताम ततश्च गुणनिषेधः केन गातिस्थाभुवाबुभ्यस्य च परस्मैपदेषु किञ्च सिचः लुगपि खलु वक्तव्यः वा न वा? एवं खलु तर्हि तत्र गातिस्थाभुवाबुभ्यस्य च परस्मैपदेषु इत्यनेन लुग् वक्तव्यः, परन्तु सद्यः नोक्तः वर्तते। यतोहि तत्र लुकः पूर्वमेव तत्र कानिचन कार्याणि विधेयानि सन्ति वा इति भाति, पश्यामः, अग्रे द्रक्ष्यामः। एतावता तदेव तन्नाम अट् गुणनिषेधः एतावत्पर्यन्तः एव आगतः अस्ति व्याख्यातः। गुणनिषेधः केन गातिस्थागुवाबुभ्यस्य च परस्मैपदेषु एभ्यः सिचः लुक् स्यात् क्षन्तव्य न भूसु अस्ति भूसु इत्येतयोः सार्वधातुके तिङि परे गुणो न स्यात् इत्युच्यते। तर्हि सिचः तु सार्वधातुकत्वं नास्ति खलु, तिंशित् सार्वधातुकम् आर्धधातुकं शेषः एवं खलु। तर्हि व्याख्यात्रा यदुच्यमानं वर्तते किं यत् गुणनिषेधः कदा भविष्यति? यदा सार्वधातुकं प्रत्ययः परतः भवति। सः कः? तिप्। सः कदा लप्स्यते? यदा मध्ये सिच् न भविष्यति। तर्हि सिचः लुक् एतावता जातः वर्तते इति चिन्तयामः सद्यः। एवं खलु पश्यामः, अग्रे ज्ञास्यते। आदौ अग्रे किं कथयितुम् इष्यते ग्रन्थकारेण तदादौ पश्यामः। कथयति, सूत्रमस्ति अग्रे सिजभ्यस्तविधिभ्यश्च इत्यस्ति। तत्र सूत्रे सिजभ्यस्तविधिभ्यः इति एकं पदं भवति। पदमिदं पञ्चमी विभक्तेः बहुवचनान्तं भवति। द्वितीयं पदं भवति च इति अव्ययपदं भवति। सम्यक् आहत्य द्वे पदे अस्मिन् सूत्रे भवतः। एवं किल? ततः प्रकृतसूत्रं प्रति नित्यं ङितः इति अस्मात् सूत्रात् ङितः इत्यनुवर्तते। ततश्च वदिष्यति तदपि अग्रे। एवं खलु झेर्जुस् इति सूत्रम् अनुवर्तते। व्याख्यातारं पश्यामः। झेर्जुस् इति सूत्रं नाम तत् सूत्रमेव अनुवर्तते। नित्यङितः इत्यङितः इति अनुवर्तते। तदाह नाम सूत्रार्थं कथयति। किं कथयति? सिचोभ्यस्तादित्यादिना इति प्राप्ते इति मूले पश्यन्तु। सिचः अभ्यस्तात् विदेश्च कथमेतावान् अर्थः आगतः? सिजभ्यस्तविधिभ्यः इत्यत्रैव वर्तते। कथं तस्य विग्रहः? सिच च अभ्यस्तश्च विधिश्च सिजभ्यस्तविधयः तेभ्यः सिजभ्यस्तविधिभ्यः एवं रीत्या तत्र विग्रहः ज्ञातव्यः भवति। अत एव सूत्रार्थः लभ्यते खलु। एवं किं मूले पश्यन्तु। सिचः अभ्यस्तात्
विदेश्च अभ्यस्तसंज्ञकाः अग्रे पठिष्यन्ते, उभे अभ्यस्तम् इत्यादिषु। सम्यक्। विदेश्च विदयः धातुः सः, तस्माच्च परस्य ङित् सम्बन्धिनः यः झि प्रत्ययः, ङित् सम्बन्धी यः झि, तस्य ङित् सम्बन्धिनः झेः जुस् स्यात्। न तत्र ङिल्लकारे लस्य प्रथमपुरुषस्य बहुवचने यः झि इति आदेशः भवति, तस्य स्थाने इति भावः कः स्यात्? जुस् इति स्यात्। एवं खलु। तत्र क्षणमेकम्। इदं वचनं बहु नाम इदं विवेचनं बहुवचनस्य कृते उच्यते। अभूतामिति रूपं तु सिद्धं, तत्र क्लेशो नास्ति। एवं खलु। इतः प्राक्तनपङ्क्तिः व्याख्यायां का? अभूतामिति। लुङस्तसि, तस्य तामादेशः चिलिः सिच् अट् सम्यक्। गुणनिषेधः, अर्थात् तत्र सिचः लोपः केन? गातिस्था उभाबुभे सिचः परस्मैपदेषु अभूताम् इति तु सिद्धम्। इदानीं बहुवचने प्रविष्टाः वयम् इति अहमेव भ्रान्तः। अतः मम भ्रान्तिम् अपाकृत्य भवतामपि यदि मया भ्रान्तिः उत्पादिता स्यात् तर्हि क्षमायाचनां कृत्वा पुनः वदन्नस्मि। सिजभ्यस्तु विधिभ्यश्च इत्यतः बहुवचनस्य विषयः आरब्धः वर्तते इति। सम्यक्। तद्व्याख्यातरा न उक्तम्, अतः अहमपि तस्यैव धारायाम् अग्रे अग्रे गतः। वस्तुतः वक्तव्यं खलु, किं वक्तव्यं? भूझि इत्यवस्थायाम् एवं वक्तव्यं खलु। न सर्वमपि व्याख्यात्रा वक्तव्यमिति नास्ति, परन्तु मम प्रमादकारणात् अहं सिजभ्यस्तु विधिभ्यश्च इत्यस्य अभूताम् इत्यत्र एव सम्बन्धं योजयन् आसम्। तथा नास्ति। यदा झि इत्यत्र बुद्धिः गता सम्यक्तया, सुप्ता बुद्धिः जागृता, तदा ज्ञातम्, अरे अभूताम् इत्यत्र आसं, कुतः झि इति आगतम् इति चेत् अस्तु, पुनः परिष्कृत्य वदामि। नाम तदेव अभूतामिति सम्पन्नं बहुवचने स्मः। सिजभ्यस्तु विधिभ्यश्च इत्यस्य च अर्थः अपि अस्माभिः पठितः। अपि च बहुवचनस्य कस्यां स्थितौ स्मः? भू झि, भू चिलि झि, भू सिच झि, चिलेः लुक्, भू झि, अडागमः भू अझि। एवं खलु। नैव, अडागमः अभूझि। नाम अत्र नाम यद्यपि रूपं साधनीयं, किम्? अभूवन्, अभूत्, अभूताम्, अभूवन् इति रूपं साधनीयं वर्तते। परन्तु तत्र तदेव काचित् समस्या, काचित् अनिष्टापत्तिः जायमाना वर्तते। अनिष्टस्य आपत्तिः अर्थात् प्राप्तिः जायमाना वर्तते, सा परिहर्तव्या वर्तते। जुस् अस्ति, सः केन विधीयमानः वर्तते? सिजभ्यस्तु विधिभ्यश्च इत्यनेन विधीयमानः वर्तते। कः अर्थः पठितः? सिचः अभ्यस्तात्, विदेश्च परस्य, नाम सिच् यः वर्तते, अभ्यस्तसंज्ञकः यः च वर्तते, विद् यः च वर्तते, अभ्यस्तसंज्ञकः अग्रे पठिष्यति इत्युक्तमेव। विद् च यः धातुः वर्तते, तस्माच्च परस्य ङित्सम्बन्धिनः झेः, नाम ङित्सम्बन्धी यः वर्तते झि, तस्य जुस् स्यात् इति प्राप्ते। नाम इति प्राप्तिः अत्र जायमाना वर्तते। एवं खलु वा न वा? प्राप्तिः यदि जायमाना अस्ति तर्हि तस्य निवृत्तेः उपायः कर्तव्यः। व्याख्याता कथयति लिङो झेर्जुस् इति शेषः अग्रे उच्यते। सूत्रम् आतः इति अस्ति। सूत्रे अस्मिन् एकमेव पदं भवति, तृतीयाध्यायस्थम् इदं सूत्रं भवति। सिजभ्यस्तु विधिभ्यश्च साक्षात् इति सूत्रसमनन्तरमेव इदं सूत्रं पठ्यते। आत् इत्यस्य पञ्चमी विभक्तेः एकवचनस्य च इदं रूपं भवति। किम्? आतः। सम्यक्। ततः कथयति
झेर्जुस् इति सूत्रम् अनुवर्तते, तस्य अनुवृत्तिः अत्र वर्तते। झेर्जुस् इति सूत्रं विधिलिङ्गे अस्माभिः पठितं भवेयुः इत्यस्य रूपसाधनवेलायां कथयति। तत्र आतः इत्यनुवर्तते, तस्य अर्थः ज्ञेयः वर्तते। अत्र किम् अनुवर्तते इति तु दृष्टं, परन्तु अर्थः ज्ञेयः वर्तते। व्याख्याता कथम् अर्थं प्रति नयन् अस्ति तत् पश्यामः। कथयति आतः सिज् लुगन्तादिति वक्तव्यम् इति वार्तिकं भाष्ये पठितं। नाम आतः इत्यत्र एव वार्तिकं पठ्यते। किम् आतः सिज् लुगन्तात् नाम कीदृशात् आतः, सिज् लुगन्तात् आतः नाम सिचः लुक् जातः अस्ति यस्मात्, अथवा सिचः लुक् यस्मात् इति किमपि तत्र विग्रहः ज्ञेयः। कथयति इति वार्तिकं भाष्ये पठितं। सम्यक् कथयति। ततश्च सिज्लुकि यद् आकारान्तं सिचः लोपः अनन्तरं यद् आकारान्तं तस्मात् परस्य, एवं खलु, तस्मात् परतः विद्यमानस्य झेः जुस् स्यात् इति लभ्यते। एवं खलु। नाम सिजभ्यस्त्विदिभ्यश्च इत्यस्य नियामकमेव इदं सूत्रं। तत्र इतोपि निमित्तं योजयन् अस्ति, योजयत् अस्ति इदं सूत्रं। किं तदेव सिज् लुकि यद् अकारान्तं, नाम सिचः लुक् यदा भवति तदा सिच् लुकि सति यतः अभू सिच् झी इत्यत्र सिचः लुक् भवति खलु गातिस्थः गुभावुभ्यः सिचः परस्मैपदेषु। तर्हि एवं रीत्या सिचः लुक् यत्र जातः भवति तत्र यत् आकारान्तं भवति, प्रकृते आकारान्तम् अस्ति वा सिचः लुकः अनन्तरं न, कः अस्ति, भू इति ऊकारान्तम् अस्ति। कथयति तस्मात् परस्य झुस् इति लभ्यते। नाम ततः परस्य विद्यमानस्य झि इत्यस्य स्थाने झुस् इति आदेशो भवति इति भावः। एवं खलु। तत्र अस्माभिः उदाहरणानि तु अग्रे पठिष्यन्ते। अधुः, अस्थुः इत्यादीनि उदाहरणानि पठिष्यन्ते अग्रे। नाम दा धातुः, धा धातुः, स्था धातुः इत्यादीनि तस्य उदाहरणानि भवन्ति। सम्यक् कथयति सिजभ्यस्त इति पूर्वसूत्रेण सिद्धे नियमार्थमिदं, नाम इदं कार्यं तु तत्र झेः जुस् इति आदेशः तु सिजभ्यस्त्विदिभ्यश्च इत्यनेनापि कर्तुं शक्यते, परन्तु नियमार्थम् इदं। नाम सिज्लुक्यन्तात् यदि झेः जुस् कर्तव्यः तर्हि सः सिज्लुक्यन्तः धातुः आकारान्तः अपेक्षितः इति दृढतया नियमः क्रियते। एवं खलु। तदाह नाम अतः नाम भाष्यस्य वार्तिकं पुरस्कृत्य अत्र सूत्रार्थः पूर्तिं गच्छति। तदाह किमाह सूत्रे पश्यन्तु। सिज्लुक्यन्तात् अदन्तात् एव झेः जुस् स्यात् इति। सिज्लुक् अदन्तात् न आदन्तात्, अवधानेन यदा पश्यामि सिज्लुक्यन्तात् सिज्लुकि आदन्तात्, एवं सिज्लुकि इति एकं पदं वर्तते, आदन्तात् इति अपरं पदं वर्तते। सिज्लुकि आदन्तात् आदन्तात् एव झेः जुस् स्यात्। कथयति अभूवन् इति। एवं खलु। तर्हि अत्र तु भू इति अस्ति, तस्य आकारान्तत्वं क्व अस्ति, नास्ति खलु, वा न वा? तस्य आकारान्तत्वं नास्ति इति कृत्वा अत्र सिजभ्यस्त्विदिभ्यश्च इति नास्ति, अतः इति नास्ति, किमपि नास्ति। अत्र झेः जुसादेशः न भवति। अतः प्राप्तिव्याजेन एव इदं सूत्रद्वयमपि बोधितम्। अग्रे एतत् सूत्रद्वयस्य विषये उदाहरणानि द्रक्ष्यन्ते।
सम्यक्। अद्यतनपाठः अत्रैव उपसंह्रियते। एतत् विचारं स्मरन्तः पुनः अग्रिमं विवरणं च पठन्तः वयम् अग्रिमे पाठे श्वः अग्रेसराः भविष्यामः। पाठस्य उपसंहृत्यै अत्रैव मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्थे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्य अस्य 30तमः पाठः अथवा 30 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।